यस्ते भण्डापि दत्तत्य सायकसहकाटः पुष्टमानिषक् सापदा समार्यन्तयाजुना सहस्तते न सहसा सहस्तता मञ्जुरिन्द्रा मञ्जुरेपासदे पासदेव मञ्जुर्होता वरुणो जातवेदा मन्योषील ते मारुषीरि च पाहिना मल्नातपसा सतोषाः अभी मल्नातपसस्तवीयां तपसा, तपसा जुदाविदिहि सदृन् अमित्रः वृत्रहादस्तु हा तमिश्चापसून्यापरात्पन्नः त्वं हि मल्ल्यविभू स्त्व जम्भोर्भामा अभिमादिशः विश्वदर्षणिः सहृः सहा नस्मास्त्व जः पृतना सुदेहि अभागः सन्नभपरेतोऽस्मितभक्त्वादभस्कम् प्रदेतः न्त्वाज्यै साहम् स्वातनोर्बलदेयायमे हि अयन्ते अस्तु ममे किर्वायम् प्रतीति कृपुरे विस्तरायः मण्यावच्चन् लभ्यमाववत्स्वहनापदस्व प्रदपाध्यापे अभिप्रे हि दक्षिणतोपभामेधा वृत्राणि जङ्घना बभूति सुहोऽपि ते धरुणम् मध्व अप्रभवापंशप्रथमापि पापा रयामुल्ना सरथमारुढम् हरिषमाणा साधुशतापरुता दिक्मेषप आयुधा संसृशान अभिप्रयम् पुनराद्युः अग्निरिवमल्नात्युहितस्तहस्तसेनानीम् नस्त हुरे हूत एधि हत्वा ये शत्रून् विभजस्तभेद ओजोऽभिमानोऽपिमृदो नृतस्ता स हस्तमल्या अभिमादिमस्ते हृजन्मृणन्वृणन् रेहि शत्रून् उग्रन्ते पाजानन्वानुरुद्रे वशीवसम् मूनयस एकजत्वम् एका बहुनावशिमन्यलिता विषम् विषम् युधचे संशुशाधि अकृत्तरित्तजा युजाभजन् जुमन्तङ्कोषम् विदजाय कृमहे विदेशकृन्द्रैवानवभ्रभोस्माकम् मल्ना अधिपापेखा प्रियन्ते नामसहुरे कृणेमसि विद्वासमुत्सङ्कता बभूता आभूत्या सहजापत्यसायकसहाविभ्यभूतमुत्तरम् कृत्वा सहमेत्येधिमहाधनश्च पुरुहूत संसृची संसृष्टन्धनविभयम् समाकृतमस्मभ्यम् दत्ताम् वरुणश्च भण्ण भियम् तथा नाहृदेषु शत्र वः पराजितासो अपनिलजन्ता